सर्वेभ्यः अद्याहं शारदामातुः जीवनचरित्रं यथामति वक्तुकामोऽस्मि। शारदामाता बहुभ्यः भक्तेभ्यः मन्त्रदीक्षां दत्तवती अस्ति। तत्र बहवः भक्ताः वदन्ति, माता मम कृते स्वप्ने आगत्य मन्त्रदीक्षां दत्तवती इति। बहूनाम् आश्चर्यमासीत्, स्वप्ने माता आगतवती इति, तद्विना मन्त्रदीक्षां दत्तवती इति अपि। माता बहुभ्यः मन्त्रदीक्षां ददाति, स्वप्ने अपि ददाति। केचन भक्ताः वदन्ति, माता अर्धं मन्त्रमेव मम कृते उपदिष्टवती इति। बहवः वदन्ति, पूर्णं मन्त्रं मम कृते उपदिष्टवती इति। एवं रीत्या शारदा माता बहुभ्यः भक्तेभ्यः स्वप्ने मन्त्रदीक्षां करोति। शारदा मातुः मेलनावसरे बहवः आश्चर्यचकिताः भवन्ति। कथमिति पृष्टौ शारदा माता यं मन्त्रं स्वप्ने उपदिशति तमेव मन्त्रं तस्य भक्तस्य दर्शनावसरे अपि उपदिशति इति सर्वेषाम् आश्चर्यमासीत्। एवं रीत्या शारदा माता सर्वेषां कृते स्वप्ने अपि मन्त्रोपदेशं कृतवती अस्ति। अग्रिमः विषयः अस्ति भगवतः श्रीरामकृष्णपरमहंसस्य महासमाधि अनन्तरं तथैव स्वामी विवेकानन्दस्य महासमाधि अनन्तरं च शशिमहाराजः इदं दक्षिणभारतदेशं प्रति शारदादेवीम् आनेतुं महान्तं प्रयासं कृतवान्, तथैव आनीतवान् च। शारदा माता अत्र दक्षिणभारतम् आगत्य चेन्नैनगरं, रामेश्वरं, मदुरैनगरम् इति सर्वत्र अटनं कृतवती। तथैव तत्र विद्यमान सर्वान् देवालयान् च दृष्टवती अस्ति। रामेश्वरे रामनाथस्वामी मन्दिरे देवस्य दर्शनावसरे तत् मृच्छिवलिङ्गं दृष्ट्वा शारदा माता स्वगतरीत्या उक्तवती, परन्तु उच्चैः उक्तवती, यथा अहं पूर्वं स्थापितवती तथैव एतत् लिङ्गम् अस्ति इति। अर्थात् ज्ञायते त्रेतायुगे सीतादेवी तथैव शारदा माता कलियुगे इति। रामेश्वरे मातुः मन्दिरगमनावसरे शशिमहाराजः 800 बिल्वदलानि स्वर्णबिल्वदलानि मात्रे रामनाथस्वामिने अर्चनार्थं सज्जीकृतवान् आसीत्। तेन स्वर्णबिल्वदलेन माता अपि सन्तोषेण रामनाथस्वामिनम् अर्चितवती। शारदा माता महिलानां पुरोगत्यर्थं महान्तं परिश्रमं कृतवती अस्ति। स्वयं सा महिला अन्येषां सर्वेषाम् आधारभूता जीवितवती। शारदा माता वदति, महिलाः पुरुषैः सह स्पर्धार्थं मा गच्छन्तु, शरीरेण मात्रं न मनसा मातृत्वमेव श्रेयसे इति शारदा माता वदति। शारदा माता आभरणानाम् उपयोगं करोति, परन्तु गुरुमहाराजः तु आभरणानां स्पर्शमपि कर्तुं न इच्छति, न शक्नोति अपि। परन्तु शारदा माता धनस्य लक्ष्म्याः आदरणं करोति, परन्तु गुरुमहाराजः न शक्नोति इति कारणेन एकवारम् एकः भक्तः शारदा मातरं प्रति गुरुमहाराजेन सह शारदा मातरं तोलयित्वा उक्तवान्। तदानीं शारदा माता उक्तवती, पुत्र, गुरुमहाराजेन सह मम तोलनं मास्तु, अहं मातृरूपिणी अस्मि इति शारदा माता उक्तवती अस्ति। शारदा मातुः विषये अभेदानन्द महाराजः गायति, देवीं प्रसन्नां प्रणतार्तिहन्त्रीं योगीन्द्र पूज्यां युगधर्मपात्रीं तां शारदां भक्ति विज्ञानदात्रीं दया स्वरूपां प्रणमामि नित्यम् इति। अस्य गीतस्य अर्थः अस्ति, देवीं प्रसन्नां प्रणतार्तिहन्त्रीं। देवी शारदा देवी सदा सुप्रसन्ना अस्ति, तथैव भक्तानां दुःखनिवारिणी आर्तिहन्त्री च अस्ति। योगीन्द्रैः पूजिता अस्ति शारदा देवी। युगधर्मस्य स्नेहस्य स्वरूपिणी अस्ति शारदा देवी। तां शारदां देवीं भक्तिं विज्ञानं च या देवी ददाति तां भक्तिविज्ञानदात्रीं देवीं दयास्वरूपां देवीं प्रणमामि अहं नित्यम् इति अस्य गीतस्य अर्थः अस्ति। एतादृशीं शारदा देवीं वयं सर्वे नित्यं प्रणमामः।